राष्ट्रपतिः द्रौपदी मुर्मुः अद्य विजेतृभ्यः डिजिटल इंडिया 2022 पुरस्कारान् प्रदास्यति। प्राशासनिक संस्थाभिः सर्वेषु स्तरेषु अभिनव डिजिटल उपक्रमाणां नवचाराणां च प्रोत्साहनं सम्मानं च अस्ति डिजिटल इंडिया पुरस्काराणाम् उद्देश्यम्। उपराष्ट्रपतिः जगदीप धनखडः अद्य नवदिल्ल्यां एनसीसी गणतन्त्र दिवस शिविरस्य औपचारिकरूपेण उद्घाटनं करिष्यति। गणतन्त्र दिवस शिविरे एतस्मिन् वर्षे सकलदेशात् नेशनल कैडेट कोर इत्येतस्य समूहस्य आहत्य 55,100 संख्याकाः आहत्य 55,100 संख्याकाः युवजनाः भागं भजिष्यन्ति। केन्द्रीय गृहमन्त्री अमित शाहः अद्य झारखण्ड छत्तीसगढयोः यात्रां करिष्यति। असौ चाईबासा कोरबा च क्षेत्रयोः भाजपादलस्य उपवेशनेषु भागं ग्रहीष्यति, जनसभांश्च सम्बोधयिष्यति। NSO इत्येतेन राष्ट्रिय सांख्यिकीय कार्यालयेन देशस्य अर्थव्यवस्थायै प्रस्तुतं प्रथमम् अग्रिमम् आकलनम्। आर्थिक विकास प्रतिशतता 7% यावत् भविष्यति। सहैव वसति गृह परिवहन संचार क्षेत्राणाम् आर्थिक विकास प्रतिशतता 13.7% यावत् भविष्यति। उत्तर भारते शीतलहर्याः घनधूमिकायाः च प्रकोपः अनुदिनं वर्धते। पर्वतीय क्षेत्रेषु हिमपातेन अन्य क्षेत्रेषु शैत्यं वर्धते। सामान्य जनजीवनं जातं प्रभावितम्। घनधूमिकया वाहनानां सञ्चालनमपि जातं प्रभावितम्। रूसद्वारा अस्थायि एकपक्षीय युद्धविरामस्य घोषणायाः अनन्तरं रूस यूक्रेन देशयोः सेनयोः मध्ये गोलवर्षणं साम्प्रतम् अपि प्रचलति। तत्रैव यूरोपीय संघस्य विदेशनीति प्रमुखेन जोसेफ बोरेल इत्येतेन युद्धविरामः मिथ्यारूपेण घोषितः। अपि च क्रीडावार्तासु भारत श्रीलंका दलयोर्मध्ये तृतीया अन्ताराष्ट्रिया 20-20 क्रिकेट स्पर्धा अद्य सायंकाले राजकोटे क्रीडिष्यते। तिसृणां स्पर्धानां श्रृंखलामालिकायां दलद्वयं साम्प्रतं यावत् समत्वं भजते। अभिवादये, अहमस्मि सत्यप्रिया। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज वार्ता प्रसारणे। अथ वार्ताः। राष्ट्रपतिः द्रौपदी मुर्मुः अद्य विजेतृभ्यः डिजिटल इंडिया 2022 पुरस्कारान् प्रदास्यति। प्राशासनिक संस्थाभिः सर्वेषु स्तरेषु अभिनव डिजिटल उपक्रमाणां नवाचाराणां च प्रोत्साहनं सम्मानं च अस्ति डिजिटल इंडिया पुरस्काराणाम् उद्देश्यम्। डिजिटल क्षेत्रे देशं सुदृढीकर्तुम् अर्थव्यवस्थां च परिवर्तयितुं प्रशासनेन डिजिटल इंडिया कार्यक्रमस्य परिकल्पना कृतास्ति। डिजिटल इंडिया अवार्ड्स् 2022 इत्यस्य उद्देश्यं न केवलं प्राशासनिक संस्थानां अपितु स्टार्टअप समवायानां डिजिटल नवाचाराणां च प्रोत्साहनम् अस्ति। कार्यक्रमे इलेक्ट्रॉनिक सूचना प्रौद्योगिकी संचार रेल मन्त्री अश्विनी वैष्णवः अपि भागं भजिष्यति। उपराष्ट्रपतिः जगदीप धनखडः अद्य नवदिल्ल्यां एनसीसी गणतन्त्र दिवस शिविरस्य औपचारिकरूपेण उद्घाटनं करिष्यति। एतस्मिन् शिविरे सर्वेषाम् 28 राज्याणाम् 8 केन्द्रशासित प्रदेशानां च 10,700 बालिकाः समेत्य आहत्य 55,100 संख्याकाः युवजनाः भागं भजिष्यन्ति। अस्य शिविरस्य समापनं जनवरी मासस्य 28 दिनाङ्के प्रधानमन्त्रिणः जनयात्रया सह भविष्यति। एतस्मिन् शिविरे जम्मूकश्मीरस्य 14,100 संख्याकाः युवजनाः, पूर्वोत्तर क्षेत्रस्य 20,100 संख्याकाः युवजनाः च सम्मिलिताः भविष्यन्ति। ध्येयम् इदं यत् गणतन्त्र दिवस शिविरस्य उद्देश्यं राष्ट्रिय राजधान्यां दिल्ल्यां गणतन्त्र दिवसम् आलक्ष्य आयोक्ष्यमाणैः महत्वपूर्ण कार्यक्रमैः देशस्य समृद्ध संस्कृतेः प्रचारं, जनानां जागरणं च अस्ति। केन्द्रीय गृहमन्त्री अमित शाहः अद्य झारखण्ड छत्तीसगढयोः यात्रां करिष्यति। सः चाईबासा कोरबा च क्षेत्रयोः भाजपादलस्य उपवेशनेषु भागं ग्रहीष्यति, जनसभाश्च सम्बोधयिष्यति।
सः झारखण्डस्य चाईबासायाः टाटा महाविद्यालय प्राङ्गणे विजय संकल्प महारैली इत्येतां जनसभाम् अपि सम्बोधयिष्यति। मध्याह्ने अमितशाह छत्तीसगढं प्रति गमिष्यति, यत्र सः कोरबायाः माता सर्वमङ्गला मन्दिरस्य दर्शनं करिष्यति। गृहमन्त्री अमितशाह कोरबायाः इन्दिरा क्रीडाङ्गणे एकां जनसभामपि सम्बोधयिष्यति। विदेश मन्त्रालयः अग्रिमे सप्ताहे वर्चुअल ग्लोबल साउथ समिट इत्येतस्य आभासीय माध्यमेन आयोक्ष्यमाणस्य वैश्विक सम्मेलनस्य आयोजनं करिष्यति। वॉइस ऑफ ग्लोबल साउथ इत्येतत् नाम्नः एतत् सम्मेलनं जनवरी मासस्य 12 दिनाङ्के 13 दिनाङ्के च आयोजयिष्यते। एतस्मिन् द्विदिवसीय सम्मेलने 10 सत्राणाम् आयोजनं भविष्यति। प्रधानमन्त्री नरेन्द्र मोदी सत्रद्वये भागं ग्रहीष्यति। एतत् आयोजनं प्रधानमन्त्रिणः नरेन्द्र मोदिनः सबका साथ सबका विकास सबका विश्वास सबका प्रयास इत्येतया सर्वहितकारिण्या भावनया प्रेरितम् अस्ति। We will be hosting a special virtual summit on 12th and 13th January 2023. That is the next week. This summit, which will be called the Voice of Global South Summit, under the theme Unity of Voice, Unity of Purpose. विदेश सचिवेन विनय मोहन क्वात्रावर्येण उक्तं यत् भारतं विकासशील देशेभ्यः सहयोग प्रदानक्रमे अग्रगण्यम् अस्ति, तथा च एतेषां सहयोगी देशानां हितानि मञ्चे वक्तव्यम् अपि करोति। India has always been in the forefront and consistently championed the cause of the developing world. We have been strongly articulating the interest and concerns of our partners in the global south in all international fora and mechanisms. Now, you're all aware of the recent global developments which have severely impacted the developing world across many domains. केन्द्र प्रशासनस्य अनवरत प्रयासैः नीतिभिः च देशस्य अर्थव्यवस्था उत्कृष्टं प्रदर्शनं करोति। सर्वे मानाङ्काः च एतस्य प्रमाणम् एव यच्छन्ति। NSO इत्येतेन राष्ट्रिय सांख्यिकीय कार्यालयेन देशस्य अर्थव्यवस्थायै प्रस्तुतं प्रथमम् अग्रिमम् आकलनम्। आर्थिक विकास प्रतिशतता 7% यावत् भविष्यति। सहैव वसति गृह परिवहन संचार क्षेत्राणाम् आर्थिक विकास प्रतिशतता 13.7% यावत् भविष्यति इत्येतत् अनुमानम् अस्ति। नवोदय विद्यालय समित्या 6ष्ठ्यां कक्षायां प्रवेशस्य पञ्जीकरण प्रक्रिया आरब्धा। नवोदय विद्यालयेन 6ष्ठ्यां कक्षायां प्रवेशार्थम् आवेदनस्य अन्तिमतिथिः जनवरी मासस्य 31 इति निर्धारिता। 6ष्ठ्यां कक्षायां प्रवेशार्थम् अभ्यर्थिनः navodaya.gov.in इत्येतस्मिन् आधिकारिक वेबपटले आवेदनं कर्तुं शक्नुवन्ति। प्रवेशपरीक्षायाः आयोजनम् अप्रैल मासस्य 29 दिनाङ्के भविष्यति। रूसद्वारा अस्थायी एकपक्षीय युद्धविरामस्य घोषणायाः अनन्तरं रूस यूक्रेन देशयोः सेनयोर्मध्ये गोलवर्षणं साम्प्रतम् अपि प्रचलति। रूसस्य रक्षामन्त्रालयानुसारं लुहान्स्क, दोनेत्स्क, ज़ापोरिज़िया क्षेत्रेषु आक्रमणानि अभवन्, यद्यपि तेषां सैनिकाः संघर्षविरामस्य पालनं कुर्वन्ति। उभौ देशौ युद्धविरामस्य पालनं न कर्तुं परस्परम् आरोपयतः यूक्रेन देशेन स्पष्टीकृतं यत् रूसदेशः स्वयमेव युद्धविरामस्य पालनं न करोति। तत्रैव यूरोपीय संघस्य विदेशनीति प्रमुखेन जोसेफ बोरेल इत्येतेन युद्धविरामः मिथ्यारूपेण घोषितः। केन्द्रीय युव कार्यक्रम क्रीडा मन्त्रिणा अनुराग सिंह ठाकुरेण ह्यः नवदिल्ल्यां Y20 शिखर सम्मेलनस्य पूर्वावलोकन कार्यक्रमः सम्बोधितः। एतस्मिन् कार्यक्रमे अनुराग सिंह ठाकुरेण Y20 शिखर सम्मेलनस्य विषयवस्तु, चिह्नं, वेबपटलं च लोकाय अर्पितम्। अत्रावसरे तेन उक्तं यत् Y20 शिखर सम्मेलनं विचाराणां प्रकटीकरणस्य सर्वोत्तम मञ्चः अस्ति। Indian youth are emerging as pioneers and fast adopters of new technology.
Our youngsters are leveraging technology and driving the startup culture, providing pragmatic solution to the socio-economic problems. Whether it is the social media-led social causes or the billion-dollar startups, India's youth is leading from the front. Y20 is a unique opportunity for you to express your vision and ideas and come up with a series of recommendations which will be submitted to the G20 leaders. केन्द्रीय मन्त्रिणा अनुरागसिंह ठाकुरेण इदमपि कथितं यत् भारतस्य युवजनाः स्वप्रयासैः नूतन स्टार्टअप प्रकल्पानां निर्माणं कुर्वन्ति। Past year, India attained the status of world's 5th largest economy. हम दुनिया की 5वीं सबसे बड़ी अर्थव्यवस्था बने हैं और उस देश को पीछे छोड़कर जिसने हमारे ऊपर 200 वर्ष राज किया। We are third globally in terms of number of startups. More than 77,000 startups in India now, with over 100 unicorns. जब दुनिया महामारी से लड़ रहा था, भारत के युवा अपने प्रयासों से, अपने पुरुषार्थ से, अपनी कंपनियों को जो स्टार्टअप्स थी, ना केवल उनको आगे बढ़ाया बल्कि इस कोविड काल में 50 स्टार्टअप्स यूनिकॉर्न का दर्जा प्राप्त की है और 100 से ज्यादा यूनिकॉर्न्स आज भारत में है। यह अपने आप में बहुत बड़ी बात है। उत्तर भारते शीतलहर्याः घनधूमिकायाः च प्रकोपः दिल्ल्यां तापमानं न्यूनतमम्। दिल्ल्यां तापमाने न्यूनता अनुदिनं वर्धते। पर्वतीय क्षेत्रेषु हिमपातेन अन्यक्षेत्रेषु शैत्यं वर्धते। सामान्य जनजीवनं प्रभावितं जातम्। राष्ट्रिय राजधान्याम् अद्य अल्पधूमिका द्रष्टुं शक्यते। दिल्ल्यां पालमक्षेत्रे दृश्यता प्रायः 200 मीटर मिताङ्का आसीत्। घनधूमिकया वाहनानां सञ्चालनमपि प्रभावितं जातम्। भारत श्रीलंका दलयोर्मध्ये तृतीया अन्ताराष्ट्रिया 20-20 क्रिकेट स्पर्धा अद्य सायंकाले राजकोटे क्रीडिष्यते। तिसृणां स्पर्धानां शृङ्खलामालिकायां दलद्वयं साम्प्रतं यावत् समत्वं भजते। प्रिय दर्शकाः, भवतां समेषां प्रिय साप्ताहिक संस्कृतपत्रिकायाः वार्तावल्याः अभिनवस्य अङ्कस्य प्रसारणं शनिवासरे अर्थात् अद्य सायं 6 वादने डीडी न्यूज़ वाहिन्या भविष्यति। अस्य एव कार्यक्रमस्य पुनः प्रसारणं श्वः रविवासरे प्रातः 7:30 वादने भविष्यति। तावत् अवश्यमेव अवलोकयन्तु। ईश्वरैरगुणैः समः देशस्य संस्कृत विश्वविद्यालय कुलपतिभिः प्रमुख स्वामी महाराजानां वरीवस्या सनातन धर्म ज्योतिः इति समर्पण पत्र माध्यमेन समनुष्ठिता। यथा श्वेतं तथा कृष्णं किमपि समरङ्गणम् अश्वः सन्ति गजः सन्ति रक्तपातो न विद्यते। प्रिय वीक्षकाः, वार्तावल्याः नूतनाङ्कस्य प्रसारणं शनिवासरे सायं 6 वादने भविष्यति। अस्य पुनः प्रसारणं च रविवासरे प्रातः 7:30 वादने भविष्यति। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।